ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैश्चोत्थतुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैश्चोत्थतुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैश्चोत्थतुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैश्चोत्थतुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैश्चोत्थतुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैश्चोत्थतुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैश्चोत्थतुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैश्चोत्थतुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैश्चोत्थतुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैश्चोत्थतुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैश्चोत्थतुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैश्चोत्थतुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैश्चोत्थतुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम्
ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम्
ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम्
ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षण्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षण्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षण्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षण्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षण्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षण्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षण्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षण्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षण्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षण्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षण्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षण्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षण्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम्
ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थितुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नाश्य नित्यं सौभाग्यमेधते सुखम्
ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचा उत्तुरंगी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचा उत्तुरंगी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचा उत्तुरंगी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचा उत्तुरंगी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचा उत्तुरंगी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचा उत्तुरंगी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचा उत्तुरंगी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचा उत्तुरंगी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचा उत्तुरंगी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचा उत्तुरंगी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचा उत्तुरंगी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचा उत्तुरंगी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचा उत्तुरंगी महिषीयजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम्
ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थतुरङ्गी महिषीयजा षड्नामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम्
ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि सञ्जपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि सञ्जपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि सञ्जपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि सञ्जपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि सञ्जपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि सञ्जपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि सञ्जपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि सञ्जपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि सञ्जपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि सञ्जपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि सञ्जपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि सञ्जपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलैचाउत्थुरङ्गी महिषीयजा शननामानि पत्नीनामेतानि सञ्जपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम्
ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलये चाउथ तुरंगी महिषी अजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम् ध्वजनिधामिनी चैव कंकाली कलहप्रिया कंकटिकलये चाउथ तुरंगी महिषी अजा शननामानि पत्नीनामेतानि संजपं पुमान् दुःखानि नश्य नित्यं सौभाग्यमेधते सुखम्